सुरभिस्तोत्रम् पुरन्दर उवाच नमो देव्यै महादेव्यै सुरभ्यै च नमो नमः गवाम्बीजस्वरूपायै नमस्ते जगदम्बिके नमो राधाप्रियायै च पदमांशायै नमो नमः नमः कृष्णप्रियायै च गवां मात्रे नमो नमः कल्पवृक्षस्वरूपायै सर्वेषां सततम् परम् श्रीदायै धनदायै च बुद्धिदायै नमो नमः शुभदायै प्रसन्नायै गोप्रदायै नमो नमः यशोदायै सौख्यदायै धर्मदायै नमो नमः स्तोत्रस्मरणमात्रेण तुष्टा हृष्टा जगत्प्रसूः आविर्बभूव तत्रैव ब्रह्मलोके सनातनी महेन्द्राय वरं दत्त्वा वाञ्छितं सर्वदुर्लभम् जगामसा च गोलोकम् ययुर्देवादयो गृहम् बभूव विश्वं सहसा दुग्धपूर्णञ्च नारद दुग्धाद् ततो यज्ञः ततः प्रीतिस्सुरस्य च इदं स्तोत्रं महापुण्यं भक्तियुक्तश्च यः पठेत् स गोमान् धनवांश्चैव कीर्तिवान् पुण्यवान् भवेत् सुस्नातः सर्वतीर्थेषु सर्वयज्ञेषु दीक्षितः इह लोके सुखं भुक्त्वा यात्यन्ते कृष्ण मन्दिरम् तत्र कुरुते कृष्णसेवनम् न पुनर्भवनन्तस्य ब्रह्मपुत्रो भवे भवेत् इति श्रीब्रह्मवैवतपुराणे प्रकृतिखण्डे इन्द्रकृतं सुरभिस्तोत्रं सम्पूर्णम्